Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. Today we will chant Dhruvakrut Bhagavat Stuti. Chanting the Dhruva Stuti, a 12-verse hymn from the Srimad Bhagavatam, grants immense spiritual benefits like divine vitality, control over senses, liberation, wealth, and self-realization by invoking Lord Vishnu's grace, awakening consciousness, removing obstacles, and ensuring one's desires align with the divine, leading to unshakable focus on God. It's believed to grant the power to overcome negativity, achieving inner peace, and attain the highest spiritual goals, making the devotee unshakable in devotion. ध्रुव उवाच योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिल शक्तिधरः स्वधाम्ना अन्याश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्. ध्रुव उवाच योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिल शक्तिधरः स्वधाम्ना अन्याश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्. ध्रुव उवाच योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिल शक्तिधरः स्वधाम्ना अन्याश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्. एकस्त्वमेव भगवन्निदमात्मशक्त्या मायाख्ययोरुगुणया महदाद्यशेषं सृष्ट्वानुविश्य पुरुषस्तदसद्गुणेषु नानेव धारुषु विभावसु वद्विभासि. एकस्त्वमेव भगवन्निदमात्मशक्त्या मायाख्ययोरुगुणया महदाद्यशेषं सृष्ट्वानुविश्य पुरुषस्तदसद्गुणेषु नानेव धारुषु विभावसु वद्विभासि. एकस्त्वमेव भगवन्निदमात्मशक्त्या मायाख्ययोरुगुणया महदाद्यशेषं सृष्ट्वानुविश्य पुरुषस्तदसद्गुणेषु नानेव दारुषु विभावसु वद्विभासि. त्वद्दत्तया वयुन एदमचष्ट विश्वं सुप्त प्रबुद्ध इव नाथ भवत्प्रपन्नः तस्यापवर्ग्य शरणं तव पादमूलं विस्मर्यते कृतविधा कथमार्थबन्धो. त्वद्दत्तया वयुन एदमचष्ट विश्वं सुप्त प्रबुद्ध इव नाथ भवत्प्रपन्नः तस्यापवर्ग्य शरणं तव पादमूलं विस्मर्यते कृतविधा कथमार्थबन्धो. त्वद्दत्तया वयुन एदमचष्ट विश्वं सुप्तप्रबुद्ध
विमुक्त इव नाथ भवत्प्रपन्नः तस्यापवर्ग्य शरणं तव पादमूलं विस्मर्यते कृतविदा कथमात्तबन्धो नूनं विमुष्टमतयस्तव मायया ते ये त्वां भवाप्यय विमोक्षण मन्य हेतोः अर्चन्ति कल्पकतरुं गुणपोपभोग्य मिच्छन्ति यत्स्पर्शजं निरयेऽपि वृणाम् नूनं विमुष्टमतयस्तव मायया ते ये त्वां भवाप्यय विमोक्षण मन्य हेतोः अर्चन्ति कल्पकतरुं गुणपोपभोग्य मिच्छन्ति यत्स्पर्शजं निरयेऽपि वृणाम् नूनं विमुष्टमतयस्तव मायया ते ये त्वां भवाप्यय विमोक्षणमन्यहेतोः अर्चन्ति कल्पकतरुं गुणपोपभोग्य मिच्छन्ति यत्स्पर्शजं निरयेऽपि वृणाम् या निर्वृतिस्तनुभृतां तव पादपद्म ध्यानाद्भवज्जन कथा श्रवणेन वा स्यात् सा ब्रह्मणि स्वमहि मन्यपि नाथ मा भूत् किं त्वन्तकासिलुली तात्पततां विमानात् या निर्वृतिस्तनुभृतां तव पादपद्म ध्यानाद्भवज्जन कथा श्रवणेन वा स्यात् सा ब्रह्मणि स्वमहि मन्यपि नाथ मा भूत् किं त्वन्तकासिलुली तात्पततां विमानात् या निर्वृतिस्तनुभृतां तव पादपद्म ध्यानाद्भवज्जन कथा श्रवणेन वा स्यात् सा ब्रह्मणि स्वमहि मन्यपि नाथ मा भूत् किं त्वन्तकासिलुलितात्पततां विमानात् भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गो भूयादनन्तमहतामलासयानां येनाञ्च सोल्बनमुरुव्यसनं भवाप्तिं नेष्ये भवद्गुणकथामृतपानमत्तः भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गो भूयादनन्तमहतामलासयानां येनाञ्च सोल्बनमुरुव्यसनं भवाप्तिं नेष्ये भवद्गुणकथामृतपानमत्तः भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गो भूयादनन्तमहतामलाशयानां येनाञ्च सोल्बनमुरुव्यसनं भवाब्धिं नेष्ये भवद्गुणकथामृतपानमत्तः यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां
देव श्रीकृष्ण नमोऽस्तुते विसर्गबिन्दु मात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.